संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम लंग लकार के बारे में जानकारी प्राप्त कर रहे थे। भूतकाल के अर्थ में लंग लकार का प्रयोग होता है, यह भी आपने जान लिया। इस पाठ में उसका अनुवर्तन करेंगे। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं लङ् लकारस्य विषये सम्यक् अभ्यासं कृतवन्तः। लङ् लकारस्य रूपाणि वाक्यानि सम्यक् ज्ञातवन्तः। यथा बालकः अपठत्, बालकाः अपठन्, अहम् अपठम्, वयम् अपठाम इत्येतादृशानि वाक्यानि बहूनि उक्तवन्तः। इदानीम् अन्यम् एकं प्रयोगं कुर्मः। सः बुद्धिमान् अस्ति। बाल्ये सः मूर्खः आसीत्। कः आसीत्? भवतः नाम किम्? मम नाम गुरुमूर्ति। गुरुमूर्तिः इदानीं स्थूलः अस्ति। बाल्ये कृशः आसीत्। कीदृशः आसीत्? समीचीनम्। एवं असुधातोः प्रथमपुरुष एकवचने आसीत् इति रूपं भवति। इदानीम् असुधातोः अन्यानि रूपाणि कथं भवन्ति इति अहं लिखामि। एवं आसीत्, आस्ताम्, आसन्, आसीः, आस्तम्, आस्त, आसम्, आस्व, आस्म एतेषां वाक्यानि इदानीं दर्शयामि कथं भवन्ति इति। सः मूर्खः आसीत्, तौ मूर्खौ आस्ताम्, ते मूर्खाः आसन्। गतवर्षे त्वं कुत्र आसीः? गतवर्षे युवां कुत्र आस्तम्? गतवर्षे यूयं कुत्र आस्त? अहं बाल्ये चटुलः आसम्। बाल्ये आवां चटुलौ आस्व। बाल्ये वयं चटुलाः आस्म। एवं असुधातोः लङ् रूपाणि उपयुज्य कानिचन वाक्यानि वदन्ति वा? भवान् वदतु। प्रकारे सिंहः आसीत्। उत्तमम्। तौ नगरे आस्ताम्। अहं मैसूरुनगरे आसम्। त्वं गतवर्षे बेङ्गलूरुनगरे आसीः किल? उत्तमम्। एवं असुधातोः विविधरूपाणां प्रयोगं भवन्तः ज्ञातवन्तः। इदानीम् एतस्मिन् विषये एव अन्यम् एकम् अभ्यासं कुर्मः। अत्र पूर्वम् इत्यस्य अधः केचन शब्दाः सन्ति। अधुना इत्यस्य अधः केचन शब्दाः सन्ति। इदानीम् असुधातोः विविधरूपाणि उपयुज्य वयं वाक्यानि वदामः। यथा पूर्वम् एषः अंकुरः आसीत्, इदानीम् एषः वृक्षः अस्ति। एतादृशानि वाक्यानि भवन्तः वदन्तु। भवान् वदतु। पूर्वं सा बालिका आसीत्, अधुना सा महिला अस्ति। पूर्वं तत्र कुटीरम् आसीत्, अधुना तत्र भवनम् अस्ति। पूर्वं सः दरिद्रः आसीत्, अधुना धनिकः अस्ति। पूर्वं एषः कोमलः आसीत्, अधुना कठोरः अस्ति। भवान् वदतु। पूर्वं
त्वं शान्तः आसीः अधुना त्वं कुपितः असि भवान् वदतु। पूर्वम् आवां मन्दौ आत्व अधुना चतुरौ स्वः भवान् वदतु। पूर्वं यूयं स्वार्थपराः आस्त अधुना सेवापराः स्थ भवान् वदतु। पूर्वम् अहं छात्रः आसम् अधुना अहम् अध्यापकः अस्मि भवान् वदतु। पूर्वम् एतौ कुरूपौ आस्ताम् अधुना एतौ सुन्दरौ स्तः पूर्वं त्वम् अपरिचितः आसीः इदानीं त्वं मित्रम् असि पूर्वं वयं दुष्टाः आस्म अधुना वयं सज्जनाः स्मः पूर्वं वयं दुष्टाः आस्म अधुना वयं सज्जनाः स्मः समीचीनम्। एवम् अस् धातोः वाक्यानि सम्यक् वदन्ति। अस भुवि धातु का लंग लकार रूपों का ज्यादा से प्रयोग होता है, इसीलिए उनका विशेष अभ्यास आपने देखा। इदानीं वयं लङ्लकारस्य अन्यमेकं नूतनम् अंशं ज्ञातुं प्रयत्नं कुर्मः। भवन्तः जानन्ति पठति इत्यस्य लङ् रूपम् अपठत्, लिखति अलिखत्, वदति अवदत्। अलिखत्, अपठत्, अवदत् एवं अकारः आरम्भे श्रूयते। एतादृशानि कानिचन रूपाणि वदन्ति वा? भवान् वदतु। अगच्छत् प्रक्षालयत् पश्यतु, इदानीं भवान् अन्यद् वदतु एकम्। अकरोत् उत्तमम्, अगच्छत् अपठत् समीचीनम्। एवमेव रूपाणि भवन्ति। इदानीम् अन्यत् क्रियापदत्रयं वदामि, भवन्तः चिन्तयित्वा वदन्तु। प्रक्षालयति, अप्रक्षालयत् प्रविशति, अप्रविशत् प्रतिवदति, अप्रतिवदत् इदानीं यानि त्रीणि रूपाणि उक्तानि तद्विषये किञ्चिदिव विश्लेषणं कुर्मः। तानि अहं लिखामि। अत्र पश्यन्तु, पठति अपठत्, लिखति अलिखत्, एतेन क्रमेण भवन्तः प्रविशति अप्रविशत् इति उक्तवन्तः। परन्तु अत्र क्रियापदानां मध्ये भेदः अस्ति, वैशिष्ट्यम् अस्ति। अपठत् इत्यत्र पठ धातुः, पठति इत्यस्य अपठत् इति लङ् रूपम्। इत्युक्ते पठ धातोः आदौ वयम् अकारं योजितवन्तः। अत्र उपसर्गः कोऽपि नास्ति। तथैव लिख धातोः अलिखत् इति लङ् रूपम्, अत्रापि उपसर्गः कोऽपि नास्ति। अतः लिख धातोः आदिभागे वयम् अकारं योजितवन्तः, अलिखत् इति लङ् रूपम्। परन्तु अत्र क्रियापदत्रयस्यापि वैशिष्ट्यम् अस्ति। अत्र विश धातुः विशति प्रविशति इति अत्र अस्ति। इत्युक्ते आदिभागे उपसर्गः अस्ति, प्रविशति। एवमेव प्रक्षालयति, क्षालयति इति अत्र मूलरूपं क्षाल धातुः। एतस्य उपसर्गः प्रक्षालयति। एवमेव प्रतिवदति, वद धातोः प्रति इति उपसर्गः अस्ति। एवं अत्र त्रयम् उपसर्गसहितम्।
अपठत् अलिखत् इत्यत्र उपसर्गः नास्ति। एवं महान् भेदः अस्ति। अतः रूपस्य विश्लेषणम् इदानीं सम्यक् जानन्तु। क्रियापदद्वये उपसर्गः नास्ति, क्रियापदत्रये उपसर्गः अस्ति। यदा उपसर्गः भवति तदा लङ् रूपं विशिष्टं भवति। पठ धातोः आदिभागे वयम् अकारं योजितवन्तः, लिख धातोः आदिभागे अकारं योजितवन्तः। एवमेव अत्र विश धातोः आदिभागे एव अकारः योजनीयः। आरम्भे उपसर्गः, अनन्तरम् अकारः, अनन्तरम् एतस्य विश धातोः तत्र लेखनम्। इत्युक्ते प्र आदौ उपसर्गः, उपसर्गस्य अनन्तरम् अकारः, अनन्तरम् एतस्य लेखनम्। कई धातुओं के पहले उपसर्ग जोड़ा जाता है, वह धातु सोपसर्ग धातु कहला जाता है। उनका लंग लकार रूप ध्यान से जानना चाहिए, क्योंकि वहां उपसर्ग के बाद धातु से पहले अ जोड़ा जाता है। इदानीम् अत्र प्रकारोत्तर अकारेण सह पुनः एतेन अकारेण सह सन्धिः भवति। अतः प्र अ प्रा इति सवर्णदीर्घसन्धिः भवति। तदा रूपं प्राविशत्, प्र अविशत्, प्राविशत्। एवं धातोः आदिभागे अकारः योजनीयः, तदा अविशत् इति रूपम्। यथा पठति इत्यत्र अपठत् इति यथा वयं ज्ञातवन्तः, विशति इत्यस्य अविशत्। इतः परम् आदौ उपसर्गः अस्ति, उपसर्गोत्तर अकारेण सह सन्धि नियमानुगुणं सन्धिः भवति, प्राविशत्। एवं प्रविशति इत्यस्य लङ् रूपं प्राविशत्। तर्हि प्रक्षालयति इत्यत्र अपि वयं किञ्चित् विश्लेषणं कुर्मः। प्रक्षालयति इत्यत्र धातुः क्षाल, क्षालयति लट् रूपम्। एतस्य लङ् रूपं भवन्तः जानन्ति, अक्षालयत् इत्युक्ते धातोः आदिभागे वयम् अकारं योजितवन्तः। इदानीं पुनः उपसर्गसहित धातुः इति कारणतः उपसर्गस्य अनन्तरम् अक्षालयत्, तदा उपसर्गोत्तर अकारेण सह सवर्णदीर्घसन्धिः प्राक्षालयत्। एवं प्रक्षालयति इत्यस्य प्राक्षालयत् इति लङ् रूपम्। एवमेव प्रतिवदति इत्यत्र वद धातुः, वदति इति लट् रूपम्। एतस्य लङ् रूपं भवन्तः जानन्ति, अकारस्य योजनम् आदिभागे। वदति इत्यस्य लङ् रूपं किम्? समीचीनम्, अवदत्। इदानीम् उपसर्गः अत्र कः उपसर्गः? प्रति इति उपसर्गः, अवदत् इति लङ् रूपं, प्रति अवदत्। इदानीम् उपसर्गोत्तर इकारस्य पुरतः अकारः अस्ति, सन्धिनियमः इदानीं यण् सन्धिः भवति। इकारोत्तरे अकारे सति यण् सन्धिः। प्रत्यवदत् इति रूपं, जागरूकतया चिन्तयन्तु। अवदत् पूर्वं प्रति इति उपसर्गः, अतः सन्धिनियमं स्मृत्वा सन्धिमपि अवश्यं कुर्मः। प्रत्यवदत् इति लङ् रूपम्। प्रविशति इत्यस्य लङ् रूपं किम्? प्रक्षालयति इत्यस्य लङ् रूपं किम्? प्रतिवदति इत्यस्य लङ् रूपं किम्? ज्ञातवन्तः खलु? प्रक्षालयति इत्यस्य लङ् रूपम् अप्रक्षालयत् इति अशुद्धमेव भ्रान्तिप्रयोगः एव। एवं उपसर्गसहित धातोः लङ् रूप कथन समये महती जागरूकता अपेक्षिता। इदानीं
उपसर्गसहितानि कानिचन क्रियापदानि अहं वदामि। भवन्तः लङ्लकारस्य प्रथमपुरुष एकवचनरूपाणि वदन्तु। यथा प्रणमति, प्राणमत् एवं रूपेण परिवर्त्य वदन्तु। आकर्षति, आकर्षत, परिपृच्छति, पर्यपृच्छत्, संहरति। समाहरति, पश्यतु, सम् इति उपसर्गः, अतः समहरत्, संहरति, समाहरत्, आनयति, आनयत्, प्रत्यागच्छति, प्रत्यागच्छत्, प्रभवति, प्राभवत्, अपकरोति, अपाकरोत्, सम्मिलति। एतत् बहु कष्टमस्ति। सम् इति उपसर्गः, मिलति इति अग्रे अस्ति। सममिलत् वदतु। सम्मिलति, सममिलत्, अवनमति, अवानमत्, बहु उत्तमं। निर्गच्छति, निरगच्छत्, विलिखति। विलिखत्, पश्यतु, वि उपसर्गः, अग्रे लिख धातुः। व्यलिखत्, बहु उत्तमम्। एवं जागरूकतया यदि वयं चिन्तयित्वा वदामः सम्यक् वक्तुं शक्नुमः। अतः लङ्लकार रूपाणि यदा उपसर्गसहितानि भवन्ति जागरूकतया प्रयुञ्ज्महे। उपसर्ग और धातु के बीच में जब अ जोड़ा जाता है तो वहाँ संधि का अवसर है तो अवश्य करना चाहिए। जैसे प्रति अवदत्, इधर यन संधि करने का अवसर है तो करना, तब प्रत्यवदत् ऐसे रूप बनता है। अगले पाठ में हम इसके बारे में और अभ्यास करेंगे। इदानीम् एकं सुभाषितं शृणुमः। काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्। काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्। व्यसनेन च मूर्खाणाम् व्यसनेन च मूर्खाणां निद्रया कलहेन वा, निद्रया कलहेन वा। काव्यशास्त्र विनोदेन कालो गच्छति धीमतां। व्यसनेन च मूर्खाणां निद्रया कलहेन वा, निद्रया कलहेन वा। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति। एतस्मिन् सुभाषिते सुभाषितकारः व्यक्तिद्वयस्य चित्रणं सम्यक् कृतवान् अस्ति। एकः धीमान्, एकः मूर्खः। धीमान् काव्यस्य अध्ययनेन अथवा शास्त्रस्य अध्ययनेन सन्तोषम् अनुभवति, तस्य कालः एवमेव गच्छति। परन्तु मूर्खस्य कालः निद्रया, व्यसनेन, कलहेन वा गच्छति। वयं बुद्धिमन्तः सन्तः उत्तमेषु कार्येषु कालक्षेपं कुर्मः। काव्य का या शास्त्र का अभ्यास करने से सज्जनों का काल व्यतीत होता है, वे उससे ही विनोद पाते हैं। लेकिन मूर्ख लोग तो दुरभ्यास से, निद्रा करने से या दूसरों के साथ झगड़ा करने से अपना समय को नष्ट कर देते हैं। इसीलिए हमें समय का सदुपयोग करना सीखना चाहिए। इदानीम् अहम् एकां कथां वदामि। कमालः कबीरस्य पुत्रः। कमालकबीरयोः मध्ये न केवलं पितापुत्रसम्बन्धः अपि तु गुरुशिष्यसम्बन्धः अपि आसीत्। गुरुः कबीरदासः सम्यक् बोधितवान् पुत्रं। पुत्रः कमालः सम्यक् तपः आचरितवान्। ध्यानं, चिन्तनं, मननं, श्रमं, सेवां सर्वं कृतवान्। तत्कारणतः तस्य
प्रगतिः वेगेन जाता। सः आत्मानं चिन्तितवान् अहं सिद्धिं प्राप्नुवन् अस्मि इति। कदाचित् कमालः गङ्गास्नानार्थं गतवान्। स्नानं समाप्य प्रत्यागच्छति स्म। तत्र जनानां सम्मर्दः आसीत्। तत्र कश्चन पाण्डुरोगपीडितः रोदनं करोति स्म। जनाः तस्य समाधानं कुर्वन्ति स्म। कमालः समीपे आगत्य पृष्टवान्, भोः भवान् किमर्थम् एवं रोदनं करोति? तदा सः श्रेष्ठी पाण्डुरोगपीडितः वदति, भोः मम जीवने इच्छा एव नास्ति, शरीरे महती वेदना भवति, अतः गङ्गायाम् आत्महत्यां करोमि। तदा कमालः वदति, भोः तथा न करोतु, जीवनम् अमूल्यं, भवान् रामजपं करोतु, गङ्गास्नानं करोतु इति वदति। सः रोगी पृच्छति, रामनाम जपेन मम पाण्डुरोगः गच्छति वा? आं गच्छति, प्रयत्नं करोतु। सः गत्वा गङ्गायां तिष्ठति, निमज्जति, परन्तु शरीरे महती वेदना अस्त्येव। तथापि पुनः द्वितीयवारं निमज्जति, तदापि वेदना न अपगता। तदा सः वदति, महोदय अहं रामजपं कृत्वा गङ्गायां निमज्जनं करोमि चेदपि मम रोगः न गतः, वेदना अस्त्येव इति वदति। तदा कमालः आगच्छति, स्वहस्तं रुग्णस्य शीर्षस्य उपरि स्थापयति। तदा आश्चर्यं भवति, रुग्णस्य वेदना अपगच्छति, पाण्डुरोगः अपि अपगच्छति। रुग्णः अपि सन्तुष्टः, परितः विद्यमानाः जनाः अपि चकिताः। ते कमालस्य जयघोषं कुर्वन्ति। जयघोषं श्रुतवता कमालेन एवं चिन्त्यते, अहम् इदानीं सम्पूर्णतया सिद्धिं प्राप्तवान् अस्मि इति। सन्तोषेण गृहमागच्छति। पिता पृच्छति, भोः भवतः मुखे कान्तिः दृश्यते, एषा का कान्तिः इति पृच्छति। कमालः उक्तवान्, मम हस्तस्य स्पर्शकारणतः एव एकस्य रोगः अपगतः, इदानीम् अहं सम्पूर्णां सिद्धिं प्राप्तवान् अस्मि इति। तदा पिता दुःखितः, मम पुत्रः अहङ्कारी जातः इति। एतस्य निवारणार्थं सः उपायं चिन्तयति। एकं पत्रं विलिख्य पुत्रस्य हस्ते ददाति। एषः पुत्रः तत् पत्रं तुलसीदासाय दातुं गच्छति। तुलसीदासः पत्रं पठति। तदा स्वशिष्यान् आज्ञापयति, भोः एतस्मिन् नगरे ये ये पाण्डुरोगपीडिताः सन्ति तान् सर्वान् आनयन्तु इति। शिष्याः बहून् रुग्णान् आनयन्ति। तुलसीदासः एकस्मिन् कलशे रामनाम विलिख्य कानिचन तुलसीपत्राणि स्थापयित्वा वदति, एतत् जलं सिञ्चन्तु रुग्णानाम् उपरि इति। तथा शिष्याः कुर्वन्ति। झटिति सर्वेषां रोगः अपगतः। एतद् दृष्ट्वा कमालस्य महत् आश्चर्यं। तस्य अहङ्कारः अपगतः। अहङ्काररहितः सन् सः तुलसीदासस्य पादयोः प्रणमति। अनन्तरं स्वगृहं गच्छति। पिता अपि एतस्य अहङ्काररहितत्वं दृष्ट्वा सन्तुष्टः भवति। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यहीं पे समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।